श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डम् 49 सर्गः रावणप्रभावदर्शनम्। ततः सकर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषतां रक्षोधिपमवैक्षत। भ्राजमानं महार्हेण काञ्चनेन विराजता मुक्ताजालावृतेनाथ मकुटेन महाद्युतिं वज्रसंयोगसंयुक्तैः महार्हमणिविग्रहैः हैमैराभरणैश्चित्रैः मनसेव प्रकल्पितैः महार्हक्षौमसंवीतं रक्तचन्दनरूषितं स्वनुलिप्तं विचित्राभिः विविधाभिश्च भक्तिभिः विवृतैर्दर्शनीयैश्च रक्ताक्षैर्भीमदर्शनैः दीप्ततीक्ष्णमहादंष्ट्रैः प्रलम्बदशनच्छदैः शिरोभिर्दशभिर्वीरं भ्राजमानं महौजसं नानाव्यालसमाकीर्णैः शिखरैरिव मन्दरम् नीलाञ्जनचयप्रख्यं हारेणोरसिराजता पूर्णचन्द्राभवक्त्रेण सबलाकमिवाम्बुदं बाहुभिर्बद्धकेयूरैः चन्दनोत्तमरूषितैः भ्राजमानाङ्गदैः पीनैः पञ्चशीर्षैरिवोरगैः महति स्फाटिके चित्रे रत्नसंयोगसंस्कृते उत्तमास्तरणास्तीर्णे सूपविष्टं वरासने अलङ्कृताभिरत्यर्थं प्रमदाभिः समन्ततः वालव्यजनहस्ताभिः आरात्समुपसेवितं दुर्धरेण प्रहस्तेन महापार्श्वेन रक्षसा मन्त्रिभिर्मन्त्रतत्त्वज्ञैः निकुम्भेन च मन्त्रिणा उपोपविष्टं रक्षोभिः चतुर्भिर्बलदर्पितैः कृत्स्नं परिवृतं लोकं चतुर्भिरिव सागरैः मन्त्रिभिर्मन्त्रतत्त्वज्ञैः अन्यैश्च शुभबुद्धिभिः अन्वास्यमानं सचिवैः सुरैरिव सुरेश्वरम् अपश्यद् राक्षसपतिं हनुमानतितेजसं विष्टितं मेरुशिखरे सतोयमिव तोयदं सतैः सम्पीड्यमानोऽपि रक्षोभिर्भीमविक्रमैः विस्मयं परमं गत्वा रक्षोधिपमवैक्षत। भ्राजमानं ततो दृष्ट्वा हनुमान् राक्षसेश्वरं मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपम् अहो धैर्यम् अहो सत्त्वमहो द्युतिः अहो राक्षसराजस्य सर्वलक्षणयुक्तता यद्यधर्मो न बलवान् स्यादयं राक्षसेश्वरः स्यादयं सुरलोकस्य सशक्रस्यापि रक्षिता अस्य क्रूरैर्नृशंसैश्च कर्मभिर्लोककुत्सितैः तेन बिभ्यति कल्वस्माल्लोकाः सामरदानवाः अयं ह्युत्सहते क्रुद्धः कर्तुमेकार्णवं जगत् इति चिन्तां बहुविधाम् अकरोन्मतिमान् कपिः दृष्ट्वा राक्षसराजस्य प्रभावम् अमितौजसः। इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये श्रीमद् सुन्दरकाण्डे 49 सर्गः।